पुष्पदी कृतवारासिं मसकी कृतराक्षसं रामायण महामाला रत्नं वंदे नीलात्मजं अंजनानंदनं वीरं जानकी शोकनाशनं कपी समक्ष हंतारं वंदे लंकाभयंकरं उल्लंघ्य सिंधु सलिलं सलिलं यशोकवह्निं जनकात्मजाय अदाय तेनैव ददाह लंका नमामि तं प्रांगली राजनेयम् आंजनेयमतिपाटलाननम् कांचनाद्रिकमनीय विग्रहम् पारिजात तरुमालवासिनम् भावयामि पवमानवंदनम् यत्र यत्र रघुनाद कीर्तनम् तत्र तत्र कृतमस्तकांजलिम् भाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसांतकम् मनोजवं मारुत तुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्यांजनेय स्तुतिः संपूर्णम् ओम शांति शांति शांति। यत्र यत्र रघुनाद कीर्तनम्
तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्यांजनेयस्तुतिः संपूर्णं ॐ शान्ति शान्ति शान्ति। मसकीकृतराक्षसम्
रामायण महामाला रत्नं वंदे नीलात्मजं अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वंदे लंकाभयंकरं उल्लंघ्य सिंधुसलिलं सलिलं यशोकवह्निं जनकात्मजाय अदाय तेनैव ददाह लंका नमामि तं प्रांगली राजनेयम् आंजनेयमतिपाटलाननम् कांचनाद्रिकमनीय विग्रहम् पारिजात तरुमालवासिनम् भावयामि पवमान वंदनम् भावयामि पवमान वंदनम् यत्र यत्र रघुनाद कीर्तनम् तत्र तत्र कृतमस्तकांजलिम् भाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसांतकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्यांजनेयस्तुतिः संपूर्णं ओम शांति शांति शांति। परिपूर्णलोचनं मा
मारुतिं नमत राक्षसांतकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्यांजनेयस्तुतिः संपूर्णं ॐ शान्ति शान्ति शान्ति। अंज
जनानंदनम वीरम जानकी शोकनाशनम कपी समक्ष हंतारम वंदे लंका भयंकरम उल्लंघ्य सिंधु सलिलम सलिलम यशोकवह्निम जनकात्मजायः अदायते नैव ददाह लंका नमामि तं प्रांगली राजनेयम् आंजनेयमतिपाटलाननम् कांचनाद्रिकमनीय विग्रहम् पारिजात तरुमालवासिनम् भावयामि पवमानवंदनम् भावयामि पवमानवंदनम् यत्र यत्र रघुनाथ कीर्तनम् तत्र तत्र कृतमस्तकांजलिम् भाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसांतकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्यांजनेयस्तुतिः संपूर्णं ओम शांति शांति शांति।
जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि स्तुतिः सम्पूर्णम् ॐ शान्ति शान्ति शान्तिः। कपीसमक्षहन्तारं
वंदे लंका भयंकरम् उल्लंघ्य सिंधु सलिलम् सलिलम् यशोकवह्निम् जनकात्मजायः अदायते नैव ददाह लंका नमामि तं प्रांगली राजनेयम् आंजनेयमतिपाटलाननम् काञ्चनाद्रिकमनीय विग्रहम् पारिजात तरुमालवासिनम् भावयामि पवमान वंदनम् भावयामि पवमान वंदनम् यत्र यत्र रघुनाद कीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसांतकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्यांजनेयस्तुतिः संपूर्णं शांति शांति शांति।